भवन्ति कृतपुण्यानां तत्पराणां श्रीसूक्तं जपेत् सदा। ॐ गणानां त्वा गणानां गणानां त्वा गणपतिं त्वा गणानां त्वा गणपतिं त्वा गणपतिं हवामहे गणपतिं त्वा गणपतिं हवामहे गणपतिं हवामहे गणपतिं हवामहे कविं हवामहे गणपतिं हवामहे कविं गणपतिं हवामहे कविं हवामहे कविं कवीनां हवामहे कविं कवीनामुपवश्रवस्तमं कवीनां उपवश्रवः ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणः ज्येष्ठराजमिदं ज्येष्ठराजं ब्रह्मणस्पदे ब्रह्मणो वेदामृतेदामृताम्बुरीं तस्मै ब्रह्मा च आयुर्कीर्तिं प्रजान्ततो भागधेयेनैवैनं प्रणयति ब्राह्मण आदिशेय उद्धरेत् ब्राह्मणो मे सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति यावतीर्वै देवतास्ता सर्वा देवविदे ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्यादिवेदिने नमस्कुर्यान्नास्ति लङ्के प्रयेतेता एव देवता प्रीणाति हरियाप्यानन्तराय सर्वस्तोमोतिरात्रोत्तममहत्त्वमति सर्वस्याप्ये सर्वस्य नित्यति सर्वमेव तेनाप्नोति सर्वं कुर्यते। ॐ अग्निर्वसुर्भव आदित्यादिव तेजो भव विष्णुरिव श्रीमान् भव आयुरायुर्भव ये श्री पद्महस्तै सुगन्धै वक्षस्थलै पुण्यसुजायमाने अभिमन्यमाने प्रमोदमाने पुत्रै पौत्रै शतं दीर्घमैश्वर्यमाधिपत्यमयं शतमानं भवति सदाय पुरुषस्येन्द्रिय आयुष्येन्द्रिये प्रतिष्ठति। माधवनेन वंशाभिवृद्धिरस्तु तथा सुजमानस्य शीघ्रमेव उन्नत प्रभुत्वाधिकार योग्यता सिद्धिरस्तु तथास्तु। पश्यति पुत्रं पश्यति पौत्रं प्रजापितुर्गणमतनयत्राजते यस्तेकं विदुषये सनब्राह्मणं नेकसंति करुजेन देवं विद्यापन मध्य వచ్చిన భవనం పంచాంగ ओम ध्रुवं तेराजामरणो ध्रुवं देवो बृहस्पतिः ध्रुवं दैत्रश्चाग्निश्चराश्रन्धारयतां ध्रुवं सर्वमुखकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूल्यता परिसिद्धेरस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्नेत्राः स्थिरैर्नगैः सुषमास्मत्करोभिः विषेम देवहितं विदायुः स्वस्ति न इन्द्रो बृहस्पतिः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अजित्कलेभिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शान्ति शान्ति शान्ति।
शांति